हर्णशावकः फलं कृष्णम् इच्छति स्म। सः तस्य मातुः प्रति अवदत्, अम्ब, अहं वनं द्रष्टुम् इच्छामि, कृपया दर्शय इति अवदत्। तदा माता वदति, वने क्रूरमृगाः निवसन्ति, ते अस्मान् मारयन्ति, अतः वनं प्रति मा गच्छ इति अवदत्। परन्तु हरिणशावकः मातुः वचनं तिरस्कृत्य वनं प्रति गच्छति। वनस्य सौन्दर्यं दृष्ट्वा सन्तोषेण नृत्यति, स्फुर्तति, रङ्गते स्म। तस्मिन् एव काले एकः चित्रकः हर्णशावकस्य पुरतः आगतः।